देवी नारायणीयं दशकं 4। त्वं तामसी सुप्तरमाधवाङ्गज श्यामारुचा मोहनताम्रलोचन एकार्णवे घोररणोत्सुकान् हरिं दैत्यो चतो स्मेरमुखी समैक्षदाः। पश्यत्यजे बाहुरणं मुरारिणा कृत्वा मधुश्रादिमवाप सत्वरम् अभ्येत्य युद्धं कुरुते स्म कैटभः श्रान्ते च तस्मिन् कृताघवं मधुः। एवं मुहुः सङ्गरविश्रमाबुभौ पर्यायतो वर्षसहस्रपञ्चकं ग्लानिं विना चक्रतुरच्युतक्लमाद् विश्रान्तिमिच्छन्नसुरौ जगादतौ। श्रान्तेन भीतेन च बालकेन च प्रभुं पुमानैव करोति संयुगं मध्ये रणं द्वौ कृतविश्रमौ युवा एकः करोम्येव निरन्तराघवम्। ज्ञात्वा हरिं श्रान्तमुभौ विदूरतः संतस्ततुर्विश्रमसौख्यवांस्ततः त्वामेव तुष्टावकृपातरङ्गिणीं सर्वेश्वरीं दैत्यजयाय माधवः। देवी प्रसीदै शरणे जितोऽस्म्यहं दैत्यद्वयेनाब्जभवं जिगांसुना सर्वं कटाक्षैस्तव साध्यमत्र मां रक्ष इति वक्तारम् अभाषता हरिं। युद्धं कुरु त्वं जहितौ मया भृशं सम्मोहितौ वक्रदृशेत्ययं त्वया सञ्चोदितो हृष्टमनामहार्णवे तस्थौ रणायाय यतुश्च दानवौ। भूयोऽपि कुर्वन् रणमच्युतो हसन् कामातुरौ ते मुखपद्मदर्शनात् तावाघतुष्टोऽस्म्यतुलौ रणे युवां ददाम्यहं वां वरमेष वाञ्छितम्। तावु चतुर्विद्धि हरेण याचकौ आवां ददावस्तव वाञ्छितं वरं न सत्यवाचौ स्वयितीरितो हरिः त्वां संस्मरन् शत्रुजिगीषयाब्रवीत्। मह्यं वरं यच्छतमद्य मे यतो वध्यो युवां स्यातमितीरितावुभौ दृष्ट्वाप्सुलीनं सकलं समूचतुः त्वं सत्यवाङ्नौ जहि निर्जले स्थले। अस्त्वेवमित्यादृतवाङ्मुदा हरिः स्वरो वृथा उर्णमिते जलोपरि कृत्वा ऋणा तच्चिरसि तदा छिनत् स्वच्छन्दमृत्युत्तव मायया गतो। द्वेषश्च रागश्च सदा ममाम्बिके दैत्यो हृदि स्तोत्रविवेकमाधवः आभ्यां करोत्येव रणं जयत्वयं तुभ्यं महाकालि नमः प्रसीद मे। नमस्ते शरण्ये शिवे चानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगद्धारिणे त्राहि दुर्गे। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय।